सन्ध्यारम्भ विजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेम भ्रमराभिराममसकृत् सद्वासनाशोभितं भोगीन्द्राभरणं समस्तसुपुनः पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितम् श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम् अपार करुणासिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम् देवे देहे च देशे च भक्त्यारोग्यसुखप्रदं बुधपामरसेव्यन्तं श्रीजयेन्द्रं नमाम्यहं परित्यज्य मौनं वटाधस्थितिं च व्रजन् भारतस्य प्रदेशात् प्रदेशं मधुस्यन्ति वाचा जनान् धर्ममार्गे नयन् श्रीजयेन्द्रो गुरुर्भाति चित्ते वन्दे गुरुपरम्परा। इदानीं श्रीशैल ज्योतिर्लिङ्गक्षेत्रतः सम्भाषणं क्रियते। पूर्वेद्युः अत्र ब्रह्मराम्बिका समेत मल्लिकार्जुनस्वामिनः कुम्भाभिषेककार्यक्रमः आसीत्। अद्य सूषा च मे सुदिनं च मे तथा अद्य गुरुपुष्य पुण्य संदर्भे यथा भानुहस्तमिति भृगुरेवती इति भौमाश्विनी इति तथा गुरुपुष्य दिव्य संदर्भे गुरुणा नूतन गुरु परिचयात्मक नाम पट्टशिष्य स्वीकार ग्रहण संदर्भे दीक्षा प्रदान संदर्भे इदानीं सम्भाषणं क्रियते। एकाधिक 90 संवत्सरे श्री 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 जगद्गुरु शंकराचार्य जयेन्द्र सरस्वती स्वामी करकमल संजात गंगाधरेन्द्र सरस्वती स्वामिनां एतावता 33 कोटि देवता सेविता इति कथ्यते स्वस्ति श्रीमदखिला इत्यत्र। तथा तद्वत् 33 वत्सरेभ्यः 33 वै देवाः इति कथ्यते। 8 वसव 11 रुद्रा 12 आदित्याः इति। तथा 33 वत्सरेभ्यः कर्नाटकदेशे यथा हेग्डे महोदयैः स्वागत भाषणे उक्तं स्वर्णलता सा काशीतः प्रसृता लता तत्र गोकर्ण प्रदेशतः अनेक प्रदेश तत्र प्रसृता सती इदानीं स्वर्णवल्ली ग्रामे सुसमृद्धा राराजते। तत्र इदानीमपि स्मर्यते यदा अस्मत् श्रीचरणाः एकाधिक 90 संवत्सरे तत्र स्वर्णवल्लीं प्रति आगताः तदा महान् कोलाहल रूपेण एतेषां सन्यासाश्रम दीक्षा समारोहः गंगाधरेन्द्र सरस्वती स्वामिपादानाम् आसीत्। सहस्राधिकानां बहूनां भक्तानां सम्मर्दः तत्र व्यवस्थापि सर्वेषां कृते भोजनव्यवस्था रामायणप्रवचनं विशेषरूपेण तत्र सन्यासदीक्षा कार्यक्रमः यथा रामायणे कथ्यते उत्सवः इति तथा एकाधिक 90 वर्षे तथा महान् कोलाहलः यः आसीत् तद् सः कोलाहलः इदानीमपि स्मर्यते। सम्यक् व्यवस्था कृता बहवः
लौकिकाः अपि आगताः, अभिज्ञा अपि आगताः, महान् उत्सवः आसीत्। तदा प्रभृति एतेषाम् अध्यक्षे कमिटी ये वर्तन्ते सदस्याः तेपि सम्यक् बद्धादराः सन्ति। स्वर्णवल्ली पत्रिका सञ्चालनं वा, भगवद्गीता अभियानं वा, अनन्तरं तत्र क्षेत्र संरक्षणं, सेतुबन्धनं विषये वा अन्य विषये वा प्रजाजागृति कार्यक्रमः, तत्र डैम विषये वा अन्यान्य विषये वा जनानां सत्सम्प्रदाय पालन विषये वा, लौकिकानां मध्ये देशभक्ति प्रचारो वा, अनन्तरं च एते तु निवृत्तिमार्गे निरताः। एतेषां यः पूर्वाश्रमपरिवारः वर्तते तेपि वर्षिताः, अतीव साधवः। तेषां गृहं प्रत्यपि तदा गतं। माता एवं पिता द्वावपि सात्विकौ। स्वर्णवल्ली मठे अतीव निष्ठया सेवां द्वाभ्यामपि कृतं। तत्रत्य परिवारे एके निवृत्तिमार्गे आगताः, अन्ये प्रवृत्तिमार्गे अग्नि उपासनायां निष्णाताः इति प्रवृत्तिरूप धर्मः निवृत्तिरूप धर्मः इति धर्मस्य विवरणम् उच्यते। तद्वत् एतेषां कुटुम्बद्वारा, पूर्वाश्रमकुटुम्बद्वारा उभावपि तत्र एके तु अग्निहोत्र उपासने, अन्ये तु तत्र वेदांत विज्ञान सुनिश्चितार्था संन्यास योगात् यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे। तथा वेदांत विज्ञाने तत्र आश्रमस्वीकारात् पूर्वमपि एतेषां परिचयः वर्तते। यदा एते तु शास्त्रचल्लजाः ब्रह्मचारी आश्रमे आसन्, तदा अत्र काञ्च्याम् एके प्रसिद्धपण्डिताः आसन्, महामहोपाध्याय एस्.आर्. कृष्णमूर्तिशास्त्रिणः इति। तैः अतीव एतेषां पाण्डित्यविषये अतीव प्रोत्साहनं श्लाघनं सर्वं कृतं। तावत् तत्पूर्वमेव एते तु काञ्चीतः सम्यक् काञ्ची क्षेत्रतः सम्बन्धः एतेषां वर्तते, काञ्चीपुर परिचयः एतेषां वर्तते। यथा पाण्डित्ये निपुणाः तथा सौजन्येन सर्वेषां मध्येपि यथाशास्त्रं धर्मानुष्ठानविषये प्रचारं कुर्वन्ति, अहर्निशं कुर्वन्ति। सञ्चारोऽपि अतीव क्लेशम् अनुभूयापि सञ्चारम्, उत्तरदेशे सञ्चारः, दक्षिणदेशे सञ्चारः, क्षेत्रसन्दर्शनं, प्रतिदिवसेपि तत्र श्रीचक्र कुङ्कुमार्चनं, तदपि तत्र स्वर्णवल्ली मठे आगत्य दृष्टं। तत्र यदा काञ्चीं प्रति आगच्छन्ति तदापि श्रीचक्रार्चनादिकं तत्र सविवरणम् एते कृत्वा आध्यात्मिकमार्गे लौकिकमार्गेपि सम्यक् दिशानिर्देशं कुर्वन्तः विराजन्ते। एतेषां मनसि यः सङ्कल्पः उत्पन्नः आनन्द बोधेन्द्र सरस्वती स्वामिनां तत्र ज्ञानमार्गे प्रवेशं कारयित्वा बोधेन्द्र सरस्वती स्वामिनः इति अस्मन् मठे भगवन्नाम बोधेन्द्र सरस्वती स्वामिनः इति नामरसायनं, नाम सिद्धांत कौमुदी इति ग्रंथ प्रणयन द्वारा तैः नाम
संकीर्तनविषये प्रचारादिकं कृतं। गोविन्दपुरमिति कावेरीतीरे वर्तते। तत्रत्याः भगवन्नाम बोधेन्द्र सरस्वती स्वामिनः तथा आनन्दघनः आनन्दमयोऽभ्यासात् इत्यत्रापि आनन्दशब्दः श्रूयते। तथा ब्रह्मानन्द अनुभूतिविषये सूचनात्मक नामकरणम् एतेषाम् एतैः कारितं वर्तते। आनंद बोधेन्द्र सरस्वती स्वामी द्वारा एतेषां गंगाधरेन्द्र सरस्वती स्वामिनां धर्म प्रचारः द्विगुणीकृतमुत्तमम् इतिवत् इतोऽधिकमपि प्रचलिष्यति। तत्र द्वाभ्यां क्रियमाण धर्म प्रचारद्वारा विशिष्य हव्यकानां लौकिक उन्नतिः वर्तते वर्धते च। लौकिक उन्नत्या साकं धार्मिक मार्गदर्शनमपि गत 33 वत्सरेभ्यः सम्यक् अनुष्ठीयमानं पश्यामः। तादृश धार्मिक ओजः लौकिक प्रज्ञा प्रतिभा आर्थिक उन्नतिश्च हव्यकानां मध्ये विशेषरूपेण संवर्धनं भविष्यति। तत्र हव्यक रत्न द्वारा नाम गंगाधरेन्द्र सरस्वती स्वामिनः हव्यक रत्न रूपेण सर्वेषामपि शिष्याणाम् आस्तिकानां लौकिक विषये विवाहादि विषयेपि श्रद्धां निधाय विधाय तथा भगवद्गीता विषयेपि प्रचारं कुर्वाणाः। तत्र यथा जयेन्द्र सरस्वती स्वामिपादैः अस्मद्गुरुचरणैः प्रजा मध्ये सोत्साहं भक्तिप्रचारः कृतः। तादृश स्वभावेन एतेपि सम्यक् कर्नाटकदेशे विशेषरूपेण विशिष्टाचारमपि पालयन्ति, सामान्यधर्ममपि प्रचारं कुर्वन्ति। एतेषां बेङ्गळूरु मध्ये यः आश्रमः वर्तते तत्रापि एकवारं श्रीचरणैः साकं तत्र आगतं। तथा स्वर्णवल्ली मठ चरित्र विषये गुरुपुष्य दिने स्वर्णाक्षरैः यथा स्मरणं भविष्यति तादृश महान् कोलाहलः अद्य सञ्जायते उत्सवः। एतदर्थं कर्नाटकदेशतः अनेके यतिवरेण्याः सर्वेपि अत्र आनंदेन तत्र आगताः। एतदपि धर्मविषये सर्वेषामपि सौजन्यदृष्टिः सुमुखता दृष्टिः अत्र वर्तते। तादृश गुरुभक्तिद्वारा रामक्षत्रियसभा एवं स्वर्णवल्ली शिष्य भक्तसङ्घद्वारा आयोजित अस्मिन् कार्यक्रमे ये ये भागं गृहीतवन्तः ते सर्वेपि तत्र सम्यक् धर्म प्रचारं कुर्वन्ति। तत्र अस्मिन् स्वर्णवल्ली नूतन शिष्य स्वीकार संदर्भे कामाक्ष्याः अनुग्रहेण अस्मद्गुरुचरणानां श्री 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 जयेन्द्र सरस्वती महाभागानां महाशयानाम् अनुग्रहेण एवमेव उत्तरोत्तरं धर्मस्य अभिवृद्धिः तत्र स्थलस्य प्रान्तस्य संरक्षणं कृषि क्षेत्र विकासः